हरे श्रीनिवास। मूकपञ्चशति पादारविन्दशतकम्। नमस्या संसज्जन्नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्खोळत् कुरळकुलकाळाहिशबले नखच्छायादुग्धोदधिपयसि ते वैद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्जसुषमा। कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्थि प्रियतमे क्षणात्ते कामाक्षि त्रिभुवनपरितापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसं ययोः साध्यं रोचिः सततमरुणिं निस्पृहयते ययोश्चान्द्रीकान्तिः परितपति दृष्ट्वा नखरुचिं ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं मृदिम्नः कामाक्ष्या मनसि चरणौ तौ तनुमहे। जगन्नेदं नेदं परमिति परित्यज्ययतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रशरणौ गवेष्यं कामाक्षि ध्रुवमकृतकानाङ्गिरिसुते गिरामैदं पर्यं तव चरणमाहात्म्यगरिमा। कृतस्नानं शास्त्रामृतसरसि कामाक्षि नितरां दधानं वैषद्यं कलितरसमानन्दसुधया अलङ्कारं भूमेर्मुनिजनमनश्चिन्मयमहा पयोधेरं तस्थं तव चरणरत्नं मृगयते। मनोगेहे मोहोद्भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षि प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपोजनिनि ते। कवीनां चेतो वन्नखररुचिसम्पर्के विबुधा स्रवन्ती स्रोतोवत्पटुमुखरितं हंसकरवैः दिनारम्भश्रीवन्नियतमरुणच्छाया सुभगं मदन्तः कामाक्ष्या स्फुरतु पदपङ्केरुहयुगं सदा किं सम्पर्क प्रकृतिकठिनैर्नाकिमुकुटैस्तटैर्निहाराद्रे रधिकमणुना योगिमनसा विभिन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलम्। पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभमभिभूतैः सचकितैः प्रवाळैरम्भोजैरपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरित नानाद्विजगणैः। चिरादृश्याहंसैः कथमपि सदा हंससुलभं निरस्यन्ती जाड्यं नियतजडमद्यैकशरणम् आदोषव्यासङ्गात् सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्या परिहसति पादाब्जयुगली। सुराणामानन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिर्विसृमरतमखण्डनतया पयोजश्रीद्वेषव्रतरततया त्वच्चरणयो विलासः कामाक्षि प्रकटयति नैषाकरदशाम्। सितिम्ना कान्तीनां नखरजनुषां पादनलिना छवीनां शोणिम्ना तव जननि कामाक्षि नमने। लभन्ते मन्दारग्रथितनवबन्धूककुसुमा प्रभासामीचीन्यं सुरपुरपुरन्ध्रीकचभराः। स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रं धरमपि च रेखात्मकतया। श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्षा पदनलिननामा विजयते। नखश्रीसन्नद्धस्तबकनिचितस्वैश्च किरणैः पिशङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः। सताङ्गं यः शङ्के सकलफलदाता सुरतरु स्त्वदीयः पादोऽयं तु हिनगिरिराजन्यतनये। वषट्कुर्वन्माञ्जीरककळकळैः कर्मलहरी हवींषि प्रोद्दण्डं ज्वलति परमज्ञानदहने। महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातस्तव चरणयज्वा विजयते। महामन्त्रं किञ्चिन्मणिकटकनादैरिव जपन् क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः। नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम्। उदिते बोधेन्दौ तमसि नितराञ्जग्मुषि दशां दरिद्रां कामाक्षि प्रकटमनुरागं विदधति। सितेनाच्छाद्याङ्गं नखरुचिपटेनाङ्घ्रियुगली पुरन्ध्रीते मातः स्वयमभिसरेत्येव हृदयम्। दिनारम्भः सम्पन्नलिनविपिन नामखिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतम्। प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिना श्चकास्ति त्वत्पादस्मरणमहिमा शैलतनये। धृतच्छायं नित्यं सरसीरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगताबोधजनकं। मुमुक्षूणां मार्गप्रथनपटुकामाक्षि पदवीं पदन्ते पातङ्गीं परिकलयते पर्वतसुते। शनैस्तीर्त्वा मोहाम्बुधिमधसमारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणीमिव झटिति कामाक्षि चरणं पुरश्चार्याभिस्ते परमथनसीमन्तिनि जनाः।